नमस्सर्वेभ्यः सुहृद्भ्यः। अयि मित्राणि, अस्मिन् काले बहवः नवीनताम् इच्छन्ति। नवीनतायामपि साम्प्रदायिकपद्धतिः भवेदिति आशां प्राप्नुवन्ति। नवीनतायां साम्प्रदायिकपद्धतिः कथं भवति इत्युक्ते केचन सम्प्रदायवादिनः साम्प्रदायिकवस्तुषु अथवा साम्प्रदायिकवस्तूनां निर्माणे प्रयतमानाः सन्ति। तत्र तु महत् स्थानं सम्पादितं गोमयस्य वस्तु। गोमयस्य वस्तु इत्युक्ते गोसम्बन्धी यद्वस्तु वर्तते तत् विशिष्टं स्थानं सम्पादितं। तत्र तु वैद्यमाध्यमेन औषधानि क्रियन्ते। एवं गृहोपयोगिवस्तून्यपि गोमयान्येव क्रियन्ते। तत्र तु मम भगिनी बालात्रिपुरसुन्दरी इति सा एकां व्यवस्थां स्थापितवती। तस्याः व्यवस्थायाः नाम गो हेर्बल् इति। हेर्बल् इति आङ्ग्लपदं, गो इति संस्कृतपदम्, उभयोः सम्मेलने गो हेर्बल् इति। अत एव आधुनिकपद्धतौ सम्प्रदायः, प्राचीनसम्प्रदायः अस्ति इति अनेन नाम्ना निरूप्यते। तत्र अधुना क्रियते यत् गोमयेन दीपपात्रं। गोमयेन दीपपात्रं कथं करणीयम् इति। वस्तुतः पित्तलस्य, ताम्रस्य वा दीपपात्राणि प्रसिद्धतया भवन्ति, रजतस्यापि भवन्ति। किन्तु गोमयेन दीपपात्र प्रज्वलने दीपपात्रमपि दीपज्वालानन्तरं प्रज्वाल्यते। तेन आनीतः आगतः यः धूमः वर्तते, सः धूमः सर्वेषाम् आरोग्यसिद्ध्यै भवति इति मनीषया दीपपात्रं वर्तिः प्रज्वाल्यते। वस्तुतः वर्तिप्रज्वालनानन्तरं दीपपात्रमपि ज्वाल्यते। एतत् अत्र विशेषः अंशः। कथम् एतद् दीपपात्रं क्रियते इति मम भगिन्याः वचोभिः एव वयम् अवगच्छामः। अयि भगिनी, अत्र गोमयेन दीपपात्रं क्रियते खलु? कथम् एतत् सम्पाद्यते? गोमयेन दीपपात्रस्य निर्माणे किं प्रयोजनं भवति? एतद् दीपपात्रं सर्वेषां कृते कथं सौलभ्येन समीपमायाति? एतत् सर्वमपि एकवारं वदतु। अनुजा, श्रीनिवास, शुभ मध्याह्नं। सर्वेभ्यः नमो नमः। अधुना गोमयस्य प्रपञ्च एव प्रचलति सर्वत्रापि। गोमयेन सर्वदा अपि करीशरूपेण वा नो चेत् आसनरूपेण वा नो चेत् विविधरूपाणि सम्पाद्य सर्वे जनाः अपि गोमयवैशिष्ट्यम् अनुभवन्ति। अतः दीपपात्रमपि तत्र अत्यन्तश्रेष्ठं भवति। यतोहि अस्माकं दिवस एव दीपेन प्रारम्भं भवति। तदर्थमेव
प्रतिदिनं वयं सर्वे अपि मृत्तिकापात्रेण वा नो चेत् रजत नो चेत् सौवर्णपात्रेण वा वयं दीपप्रज्वलनं कुर्मः। किन्तु गोमयपात्रेण गोमयदीपपात्रेण वयं दीपं प्रज्वालयामः चेत् तत्र एकं भवति, गोमयम् अत्यन्तवैशिष्ट्यं भवति आरोग्यविषये। पुनः गोमये सदा लक्ष्मी वसति। तदर्थमेव गोमयेन दीपपात्रेण वयं दीपं प्रज्वलनं कुर्मः चेत् लक्ष्मी एव सर्वदा अस्माकं गृहे एव वसति निश्चयेन। अतः गोमयेन दीपपात्राणि आवां कुर्वः। मम पौत्री चेतना अहमपि तत्र प्रथमतः दीपपात्रं कथं कुर्यात् इति एकवारं पश्यन्तु। तत्तु मौल्ड् भवति। मौल्ड् इत्युक्ते संस्कृते किं वदन्ति इति अहं न, प्रतिकृतिः भवति दीपपात्रस्य। एवम् अस्मिन् किञ्चित् गोमयस्य पिण्डं स्वीकृत्य प्रतिकृतिः एकवारम् प्रथमतः घृतेन लेपनं कुर्यात्। आर्द्रीकृत्य अनन्तरं घृतेन लेपनं कुर्यात्। अनन्तरं गोमयपिण्डं प्रतिकृतौ घृतेन लेपनं भवेत्। तत्पूर्वम् आर्द्रीकरणं भवेत्। प्रतिकृतेः आर्द्रीकरणं, तदनन्तरं प्रतिकृतौ घृतस्य लेपनम्। अनन्तरं तस्मिन् पिण्डं निधाय, गोमयस्य पिण्डं निधाय, अनन्तरं प्रतिकृतेः उपरि पिधानं करणीयं, किञ्चित् नोदनं करणीयं। येन आकारेण पिधानं भवति तेन आकारेणैव दीपपात्रम् आयाति प्रतिकृतेः। एवं रूपेण भवति तत्। एवं प्रतिकृतौ निर्मितं दीपपात्रम् एतत् एवं रूपेण दीपपात्रम् आयाति। गोमयस्य दीपपात्रेण दीपप्रज्वालने देवतानां सन्तुष्टिः भवति। एवं पर्यावरणस्य सुरक्षा भवति। एवं गृहजनानाम् आरोग्यमपि सिद्ध्यति। अतः ये इच्छन्ति ते सर्वेपि मम भगिन्याः दूरवाणी सङ्केतम् आश्रित्य दूरवाणीसङ्ख्यया ये दूरवाणीं कुर्वन्ति तेषां कृते एतत् सर्वमपि मम भगिनी प्रापयति। इतोपि एकं विषयं वक्तुम् इच्छामि। गोमये 300 आक्सिजन् प्राणवायुः भवति। गोमये तावत् 300 विध प्राणवायु भेदः भवति। 300 प्रतिशतं 30% प्राणवायोः उत्पादः भवति गोमयात्। तदधिकं करीषे 50% भवति। तदधिकम् इतोपि 65% प्राणवायुः उत्पन्नो भवति गोमय तत्र करीषम् अनन्तरं प्रज्वलन अनन्तरं यत् भस्मः भवति, भस्मे 65%, भस्मनि 65% अर्थात् आक्सिजन् भवति, प्राणवायुः भवति। तदर्थमेव गोमयं वा नो चेत् करीषं वा नो चेत् अनन्तरं भस्म वा सर्वमपि अस्माकं आरोग्ये करीषं नाम किमिति किञ्चित् स्पष्टतया वदतु। एतत् पिण्डं भवति खलु पिण्डं तत्र आतपे निधाय कानिचन दिनानि यावत्
शुष्कीक्रियते तर्हि तत् करीशं भवति। करीशं भवति। अर्थात् गोमयस्य पिण्डं यथा आतपे स्थाप्यते, आतपे तावत् यथा शुष्की भवति गोमयपिण्डं तत् करीशम् इति कथ्यते। तेलुगुभाषायां वयं पिडका नो चेत् मुठा इति कथयामः। एतत्तु प्रतिदिनमपि देवपूजायां वयं गोमयपात्रेण दीपप्रज्वालनं कुर्मः चेत् सर्वकार्यार्थसिद्धिः भवति इत्यपि ग्रन्थे वर्तते। तदर्थमेव वयम् एवं प्रकारेण दीपपात्राणां निर्माणं कुर्वन्ति भवन्तः। भवतु, सम्यक् अस्ति। अयि मित्राणि शृण्वन्ति खलु, पश्यन्ति अपि च। भवन्तः अपि दीपपात्रं गोमयेन गृहे स्थापयेयुः इति इच्छन्ति तर्हि अवश्यं मम भगिन्याः सङ्ख्यायाः विषये दूरवाणीं कुर्वन्तु। इतोपि बहूनि वस्तूनि स्वयं निर्माय अनया संस्थया, मम भगिन्याः या संस्था वर्तते गो हेर्बल् इति, श्रीबाला हेर्बल् इति या संस्था वर्तते, तया संस्थया गोमयानि बहूनि वस्तूनि वितरति एषा भगिनी। एषैव न, अस्याः पौत्री अपि श्रद्धया दीपपात्रनिर्माणविषये प्रवर्तते। दीपपात्रं सम्यक् करोति, कृत्वा बहूनि दीपपात्राणि तत्र आतपे शुष्कीकरणार्थं तत्र स्थापितानि भवन्ति। आभ्यां यत् कर्म इदानीं गोमयदीपपात्रनिर्माणरूपं वर्तते तत् पुनः पश्यन्तु। एतत् इच्छन्ति तर्हि अवश्यं अनया संस्थया भवन्तः अपि एतादृशवस्तूनि प्राप्तुं भवन्तः अपि शक्नुवन्ति। अतः गोमातरं पूजयन्तु। गोमातुः अनुग्रहाय सदा प्रयतमानाः भवन्तु। यतः अस्माकं भारतदेशस्य संस्कृतिः गोष्वेव भवति। गोमातुः पूजने एव अस्माकं संस्कृतिः सुस्थिरा भवति। गावो विश्वस्य मातरः। वेदे अपि गवां प्रसङ्गः बहुत्र आगतः अस्ति। अतः वेदप्रसिद्धा देवता गोमाता इति कृत्वा गोसम्बन्धीनि वस्तूनि यानि वर्तन्ते तानि सर्वाण्यपि तेषां सर्वेषां वस्तूनाम् उपयोगं वयमपि कुर्मः। अतः एतदर्थं भवन्तः सिद्धाः भवन्तु। अस्य निर्माणकार्यस्य विषये भवताम् अभिप्रायम् अधस्तने तत्र व्याख्यानपेटिकायाम् अवश्यं तत्र भवताम् अभिप्रायं ददतु। अतः एतत् वीडियो अवश्यं सर्वेषां कृते वितरन्तु इति वयं प्रार्थयामः। धन्यवादाः, नमो नमः सर्वेभ्यः। एतत् अवकाशं दत्तवान् मम संस्कृतं विस्मरामि अधुना। मम अनुजस्य सुभाषिषः इति कथयति मम भगिनी। इमेव खलु। अतः नमः सर्वेभ्यः।